बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थं चान्तिकेतत् बहिः अन्तः च भूताना अचरं चरम् एवच सूक्ष्मत्वात् तत् अविग्नेयम् दूरस्थं च अन्तिके च तत् बहिरन्तश्च भूतानां बहिरन्तश्च भूतानां अचरञ्चरमेवच अचरञ्चरमेव च सूक्ष्मत्वात्तलविज्ञेयम् सूक्ष्मत्वात्तलविज्ञेयम् धूरस्थञ्चान्ति केचन तत् धूरस्थम् चान्ति केचन तत् के बहिरन्तश्च भूताना अचरञ्चरमेव च बहिरन्तश्च भूतानामचरञ्चरमेव च सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थम् चान्तिकेच तत् सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थम् चान्तिकेचतत् बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्